आवाहयामि नीलवलम् आपोहिष्ठामया भुव ऊर्जे साधनाभैरणायकस्योपस्वतमारसत्सब्दादः भुजदीर्घमहाद्रामुखे शुद्धो दक्षान्नान्तरं भव श्रीगन्धं धारयामि ఒక పుష్పం తీసుకొని గంధంలో వచ్చి అక్కడ పెట్టండి గంధద్వారాం దోదక్షామత్తపుష్టాం కరేశం విశ్వదేగం సర్వభూతాహం తామిహో ఉపహ్వయే శ్రియం భవ శ్రీగంధం ధారయామి శ్రీగంధపునాంతరం భవ హరిద్రాజమకుంకుమచూర్ణోపేతం సమర్పయామి పసుపు కుంకుమ అక్షంతలు ఒక్కొక్క పువ్వు సపరేట్ श्रीगंधमनान्तमलिद्राजमकुङ्कुमचूर्णोपेतमान्तरमुदि स्वतक्षतान् परकल्पयामि ओम आयनेते परायनेते दुर्वारोहं पुत्रकृणे राज्यमण्डले एकस्य समुद्रस्य गृहाय मे अक्षितानान्तरः इति पुष्पैः पूजयामि एवं पुष्पं वेदं पुष्पमान् प्रजाभान् चन्द्रमापायतं पुष्पम् आयतमान् भवति इति पुष्पैः पूजयामि मनसुलो ओम गं गणपते चुट्टुमुट्टु पुष्पालु ओम सुमुखाय नमः ओम एकदन्ताय नमः ओम कपिलाय नमः ओम गजकर्णिकाय नमः ओम लंबोदराय नमः ओम विकटाय नमः ओम विघ्नराजाय नमः ओम धूमकेतवे नमः ओम गणाध्यक्षाय नमः ओम पालचन्द्राय नमः ओम वक्रतुण्डाय नमः ओम शूर्पकर्णाय नमः ओम हेरम्बाय नमः ओम स्कन्दपूर्वजाय नमः ओम स्कन्धाग्रजाय नमः ओम सर्वसिद्धिप्रदायकाय नमः ओम सिद्धिबुद्धिसमेत श्रीमहागणाधिपतये नमः गं गणपतये नमः नानाविधपरिमलपत्रपुष्पैनान्तरम् अक्षतां समर्पयामि अक्षतान् समर्पयामि धूपमाग्रापयामि आनं धूपोऽयं प्रतिकृषतां धूपमाग्रापयामि स्थापयामि पूजयामि ओम भूत्वाहं भुवस्वाहा ओम भूत्वस्वाहा धूपदीपानान्तं युद्धाजनान्तं हंसार्थं कदलीफलं రెండు అరటిపళ్ళు పుస్తకం పెట్టండి